करेण च महासिंहन्तम् चकर्श्च जगर्ज च कर्षतस्तु करम् देवी खड्गेन निरकृन्तत ततो महासुरो भूयो माहिषं वपुरास्थितः तथैव क्षोभयामास त्रैलोक्यं स चराचरम् ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमम् पपौ पुनः पुनश्चैव जहासारुणलोचन नर्दचासुरःसोऽपि बलवीर्यमदोद्धतः विषाणाभ्याम् चिक्षेप चण्डिकाम् प्रतिभूधरान् सा च तान्प्रहितांस्तेन चूर्णयन्ती शरोत्करैः उवाच तम् मदोद्धूतमुखरागाकुलाक्षरम् देव्युवाच गर्जगर्जक्षणम् मूढ मधु यावत् पिबाम्यहम् मया त्वयि गर्जिष्यन्त्याशुदेवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य पादेनाक्रम्यकंठेच महासुरम् पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततः सोऽपि पदाक्रान्तस्तया अर्धनिष्क्रान्त एवासीद्देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्छित्त्वानिपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यम् ननाशतत् प्रहर्षम् सकला देवतागणाः तुष्टुवुस्तांसुरादेवीम् सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरोगणाः इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे श्रीदेवीमाहात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः